व्याख्या मुद्रां करसरसिजे पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुक्पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृतशौर्यम् इति आमुक्पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि द्वितीयाह्निकस्य व्याख्यानं चलति। अद्य सर्वत्र लोहितादिकतन्तेभ्यः इति सूत्रस्य व्याख्यानं भवति। एतत् सूत्रं काशिका ग्रन्थे कथं व्याख्यातमस्ति तद् विचारयामः। काशिका ग्रन्थे एतद् विषये लिखितम् अस्ति। यायः इत्येव, अर्थात सर्वत्र लोहितादिकतन्तेभ्यः इति सूत्रमपि स्फ प्रत्ययं विदधाति। कस्मात् विदधाति? ययन्तात् एव विदधाति। यथा प्राचां स्फ तद्धितः इति सूत्रं पूर्वपठितमासीत्। तत्सूत्रं प्राचाम् आचार्याणां मतेन ययन्तात् स्त्रियां स्फ प्रत्ययं विदधाति। एवमेव एतदपि सूत्रं यद् वर्तते तदर्थम् एतत् अस्ति। प्राचां स्फ तद्धितः इति सूत्रं वैकल्पिकम्, विकल्पेन तत्कार्यं विदधाति। एतच्च सूत्रं नित्यार्थम् उच्यते। अतएव अत्र काशिकाकारः वदति पूर्वेण विकल्पे प्राप्ते नित्यार्थं वचनम्। सर्वत्र लोहितादिभ्यः कतपर्यन्तेभ्यः ययन्तेभ्यः स्त्रियां स्फ प्रत्ययः भवति। अत्र लोहितादिगणेपि तत्र अनेके शब्दाः वर्तन्ते। तो तत्र लोहित शब्दम् आरभ्य कत शब्द पर्यन्तम् इत्युक्तिः अस्ति अत्र। यतोहि अत्र एतस्मिन् सूत्रे अत्र लोहित शब्दम् आरभ्य कत शब्द पर्यन्त से कतन्तेभ्यः इत्युक्तमस्ति। लोहितादिभ्यः कत पर्यन्तेभ्यः ययन्तेभ्यः, अर्थात ये प्रत्ययान्ताः एवं भूताः ये शब्दाः सन्ति ते शब्दाः अत्र गृहीताः भवन्ति। तेभ्यः शब्देभ्यः यय प्रत्ययान्तेभ्यः स्त्रियां स्फ प्रत्ययः भवति। अर्थात स्त्री देते, स्त्रियाणां स्त्री देते स्फ प्रत्ययः भवति। अत्र कत शब्दः स्वतन्त्रं यत् प्रातिपदिकं तदवधित्वेन परिगृह्यते। कत शब्दः किन्तु स्वतन्त्रं यत् प्रातिपदिकं कत इति तद अवधित्वेन, अर्थात तत् सम्मिल्य गृह्यते। तेन कपि शब्दात् परः कपि कत इति न प्रातिपदिकवयः कुरु कत इति। अर्थात कपि शब्दात् परः यः कत शब्दः एवं रूपेण कपि कत शब्दः तादृशः शब्दः गृह्यते।
अत्र प्रातिपदिकावयवः कुरुकत् एवं रूपेण एते शब्दाः अत्र न गृह्यन्ते। यथा अत्र लोहितस्य अपत्यं लौहित्यं, लौहित्यः, एवं संशिति इति शब्दः, संशितेः अपत्यं सांशित्यं, बभ्रोः अपत्यं बाभ्रभ्यम्, एतेभ्यः अत्र श्फ प्रत्ययः भवति। श्फ प्रत्यय सति लोहित्यायिनी, सांशित्यायिनी, बाभ्रव्यायिनी इति भवति। पूर्वं श्व प्रत्यय अनन्तरं गीष् प्रत्ययः। अत्र एका कारिकापि काशिकाकरम् उपस्थापिता। कर्णवात् तु शकलः पूर्वः, कतात् तु उत्तर इष्यते, पूर्वोत्तरौ तदन्तादि स्फाणौ तत्र प्रयोजनम्। किं तात्पर्यम् एतस्याः कारिकायाः? अत्र एतस्याः कारिकायाः विषये अत्र उच्यते, कर्ण शब्दात् पूर्वः यः कत शब्दः, तो कर्ण शब्दात् पूर्वः कत शब्दात् उत्तरः शकल शब्दः इष्यते। कर्णात् तु पूर्वः शकलः, कदात् उत्तरः, अर्थात कर्ण शब्दात् पूर्वः या अथ च कत शब्दात् यः उत्तरः एवं भूता यः शकल शब्दः स इत्र गृह्यते। कत शकल कर्णेति एतेषां सन्निवेशः अत्र करणीयः। तेन किं भवति? पूर्वोत्तरौ तदन्तादौ स्फाणौ तत्र, पूर्वोत्तरौ तदन्तौ, अर्थात शकल शब्दः अन्तः आदिश यथा क्रमम् ययोः पूर्वोत्तर गणयोः तौ एवं भूतौ अत्र गणपठितौ गृह्येते। तत्र प्रथमः गणः कः? लोहितादिः च, सः तत्र लोहितादिः गणः शकल शब्दान्तः तत्र गृह्यते। एवं उत्तर गणः अत्र वर्तते शकल शब्दादिः। एवं एतेषां तत्र स्वरूपम् आयाति। प्रयोजनं किमस्ति एतस्य? स्फाणौ तत्र प्रयोजनम्, तथा श्फ प्रत्ययस्य विधानम् अण प्रत्ययस्य विधानं तत्र प्रयोजनं विद्यते। एवं काशिकाकारः एतस्य व्याख्यानं विदधाति। प्रातिपदिकेषु अन्यथा पाठः स एवं व्यवस्थापयितव्यः इति मन्यते। प्रातिपदेषु यः अन्यथा पाठः वर्तते तस्य व्यवस्थापनं कथं स्यात्, कथं तद् व्यवस्थापयितव्यं भवेत् इति एवं रूपेण तस्य समाधानं कर्णात् तु शकलः पूर्वः, कदात् उत्तरः इष्यते, पूर्वोत्तरौ तदन्तादि स्फाणौ तत्र प्रयोजने एवं रूपेण अत्र प्रतिपादितम्। कतन्तेभ्यः इति बहुव्रीहि तत्पुरुषयोः एकशेषः। कत अन्तः अस्य इति कतन्तः, कतस्य अन्तः इति कतन्तः इति एव रूपेण कतन्त इति शब्दः यः वर्तते तत्र बहुव्रीहि समासोऽपि वर्तते। एवं तत्पूर्वं कतस्य अन्तः कतन्तः, कतः अन्तः यस्य इति कतन्तः। कत अन्त इत्यत्र स्कन्धादिषु प्ररूपं भवति, तेन कतन्त इति शब्दः निष्पद्यते। अत्र कतन्तस्य इति कतन्तम्, कतन्तौ, अत्र बहुव्रीहि तत्पुरुषयोः एकशेषः। तथा कर्णादिभ्यः गोत्रे इति, अत्र तथा कर्णादिभ्यो गोत्रे इति अत्र एतेषां स्थितिः वर्तते। तत्र पुरुषवृत्त्या संगृहीतः मध्यपाती शकल शब्दः ययन्तः, तत्पुरुषवृत्त्या तथा तत्पुरुष समासः यदा क्रियते कतस्य अन्तः कतन्तः एवं रूपेण तत्र मध्यपाती शकल शब्दः ययन्तः अत्र गृह्यते। प्रत्ययद्वयमपि प्रतिपद्यते, अर्थात तत्र पूर्वं यः प्रत्ययः अनन्तरं तत्र प्रत्ययद्वयम्, अर्थात पूर्वं श्व प्रत्ययः अनन्तरं ङीष् प्रत्ययः इति। एवमेव शाकल्यायिनी, शाकल्यस्य इमे छात्राः शाकलाः, एवं रूपेण अत्र अण् प्रत्ययः श्व प्रत्ययः
उभयोः प्रत्यययोः अत्र तादृशः विचार अत्र संजातः। तो एवं रूपेण काशिका ग्रंथे एतत् सूत्रं व्याख्यातम्। पश्यामस्तावद्वयं भाष्ये कीदृशं चिन्तनमस्ति तस्मिन् सूत्रे। अत्र भाष्यकारः एतदेव पूर्वं विचारयति, सर्वत्र ग्रहणं किमर्थम्, सर्वत्र लोहितादिकतन्तेभ्यः इति यत् सूत्रं वर्तते तत्र सर्वत्र इति शब्दग्रहणस्य किं प्रयोजनं, किमर्थं तत्र सर्वत्र इति शब्दः दत्तो वर्तते। प्राचाम एव हि स्यात्, अर्थात् सर्वत्र शब्दः न भवेत् चेत् प्राचाम अश्वा तद्धिता इति सूत्रात् तत् प्राचाम इत्यस्य अनुवृत्तिरत्रापि स्यात्। तेन प्राचाम मते एव अत्र लोहितादि कतन्तेभ्यः शब्देभ्यः अत्र अश्वा प्रत्ययः स्यात्, तत्रापि च वैकल्पिकः स्यात्। अतः अत्र सर्वत्र इति ग्रहणं कृतं वर्तते। एतस्य खण्डनं विदधाति भाष्यकारः, नैतदस्ति प्रयोजनं सिद्धं प्राचाम पूर्वेण, अर्थात् प्राचामश्व तद्धिता इति सूत्रं तु पृथक्तया वर्तते। यदा केवलं लोहितादिकतन्तेभ्यः इत्येव स्यात् तर्हि प्राचाम मतं तु गतम्। तर्हि यदा प्राचाम मतेनैव लोहितादिभ्यः कतन्तेभ्यः आवश्यकं वर्तते तर्हि तत्तेनैव तत्र स्यात्। पृथक्तया अत्र सर्वत्र लोहितादिकतन्तेभ्यः इति सूत्रे सर्वत्र ग्रहणं किमर्थम्, नैतदस्य प्रयोजनं सिद्धं प्राचाम पूर्वेण उच्यते। इदं तर्हि प्रयोजनं सर्वाशेमेव यथा स्यात्, सर्वेषामेव यथा स्यात्। सर्वेषाम् इत्युक्ते सर्वेषाम् अपवाद विषयाणाम् अपि स्यात् इत्यर्थः। इह अनुपयोगात् पूर्वक्षेत्रेण सर्वत्र ग्रहणं संबध्यते। इह अर्थात् प्राचामश्व तद्धिता इत्यत्र सर्वत्र इत्यस्य अनुपयोगात् अत्र पूर्वसूत्रेण सर्वत्र ग्रहणं संबध्यते। तेन अन्यत्र सर्वत्र विधेयस्य आवट्यायिनी अत्र प्राचामश्वा इति सिद्धः भवति, अन्यथा हि आवट्या इत्येव रूपं स्यात्। उदीचां सावकाशः परत्वात् प्राचामश्वा बाधेत्, श्वं बाधेत्। उदीचां सावकाशः परत्वात् प्राचामश्वं बाधेत इत्युक्तं वर्तते। तत्र एवं तर्हि प्रयोजनं सर्वेषामेव यथा स्यात्। आवट्यानि चापं बाधिता अश्वा यथा स्यात्, तत्र चाप् प्रत्ययं प्रवाद्य श्वा प्रत्ययः यथा स्यात्। एतदर्थम् अत्र सर्वत्र ग्रहणं कृतम्। लोहितादि शाकल्यस्य उपसंख्यानम् उच्यते। लोहितादि शाकल्यस्य मतस्य उपसंख्यानम् अत्र करणीयम्। शाकल्यायनी अर्थात् शाकल्य शब्द स्त्रीत्वविवक्षायाम् अत्र शकल शब्दः, तस्मात् शकल शब्दात् यय प्रत्ययः, अनन्तरं ययन्तात् शाकल्य शब्दात् तत्र स्त्रीत्व विवक्षायां स्त्री देत्ते अत्र श्फ प्रत्ययः भवति अनेन सूत्रेण। अनन्तरं स्वादिकार्ये कृते शाकल्यायिनी इति सिद्ध्यति। श्वानन्तरं शित्वा तत्र ङीष् प्रत्ययः भवति। ननु यदि पुनः अयं शकल शब्दा लोहितादिषु पठ्येत, अयं शकल शब्दा लोहितादिषु पठ्येत तर्हि स्वतः एव तस्मात् स्यात्। उच्यते नैवं शक्यम्। हि शाकल्यच्छात्राः शाकलाः कर्णादिभ्यो गोत्रे इति अण न स्यात्। कर्णादिभ्यो गोत्रे इति सूत्रेण अत्र शाकल्यस्य छात्राः शाकलाः इत्युच्यते। तर्हि कण्वादिभ्यो गोत्री सूत्रेण अत्र अण प्रत्ययस्य प्राप्तिः स्यात्। एतदर्थम् अत्र एतेषां लोहितादिगणे पाठः सकल शब्दस्य नास्ति इति उच्यते। एवं तर्हि कणवात् तु शकलः पूर्वः, कणशब्दात् शकल शब्दः पूर्वः पठितव्यः। शकल शब्दः अत्र कणशब्दात् पूर्वः पठितव्यः। कदात् उत्तर इष्यते, कत शब्दात् शकल शब्दः उत्तरः पठितव्यः। पूर्वोत्तरौ तदन्तादि, पूर्वोत्तरौ गणौ तदन्तादि द्रष्टव्यो। अर्थात ये कर्णवादास्ते शकलादयः, ये कतपर्यन्तः ते शकलपर्यन्तः, एवं रूपेण तेषां गणना भवति। तत्र उच्यते प्रयोजनं किं भवति।
तद उच्यते स्फाणौ तत्र प्रयोजनम् स्फ प्रत्ययस्य विधानम् अण प्रत्ययस्य विधानम् एतस्य प्रयोजनं भवति। अग्रे तावत् उच्यते तथैवं सति स्फाणौ सिद्धौ भवता एवं रूपेण तत्र स्फ प्रत्ययस्य विधानं भवति अण प्रत्ययस्य विधानं भवति। एतस्मिन् विषये अपरमपि श्लोक वार्तिकमत्र भगवता भाष्यकारेण प्रतिपादितं कर्णात् तु शकलः पूर्वः कदा तुत्तरिष्यते पूर्वोत्तरौ तदन्तादि स्फाणौ तत्र प्रयोजनम् अर्थात् तत्र यः तदेव वार्तिकं सर्वम् अत्र स्मरति। पुनः अत्र शकल शब्दः कीदृशः कर्णात् कण्व शब्दात् सकल शब्दः पूर्वः पठितव्यः एवं शकल शब्दः कत शब्दात् शकल शब्दः उत्तरः पठितव्यः एवं अत्र पूर्वोत्तरौ अत्र गणौ तदन्तादि अर्थात् शकलान्त एवं तत्र कर्णा कतादि एवं रूपेण तत्र भवति। तत्र मुख्यं प्रयोजनं वर्तते स्फाणौ तत्र प्रयोजनं स्फ प्रत्ययस्य विधानम् एवं तत्र अण प्रत्ययस्य विधानम्। यथा शाकल्यस्य छात्राः शाकलाः अत्र कर्णादिभिः गोत्री इति शैष्काः अण प्रत्ययः अत्र भवति। एवं रूपेण एतत् सूत्र विषये भगवता भाष्यकारेण प्रतिपादितम्। अग्रे सूत्रं वर्तते तावत् कौरव्य माण्डूकाभ्यां च इति सूत्रं वर्तते। कौरव्य माण्डूकाभ्यां च इति सूत्रविषये अत्र काशिकाकारः लिखति कौरव्यः माण्डूकः इत्येताभ्यां स्त्रियां स्फ प्रत्ययः भवति। अर्थात् कौरव्य शब्दात् माण्डूक शब्दात् अत्र कुरु शब्दात् यय प्रत्यय सति कौरव्यः इति रूपं भवति। एवं तत्र मण्डूक शब्दात् अणि सति माण्डूकः इति भवति। इत्येताभ्यां कौरव मण्डूकाभ्यां स्त्रीद्वैते स्फ प्रत्ययः भवति इति निर्देशः। कुर्वादिभ्योऽणे कृते ढक्ष मण्डूकात् इति अणिच्च कौरव्य इत्यत्र कुर्वादिभ्योऽणे इति सूत्रेण तृणीय प्रत्ययः ढक्ष मण्डूकात् इति तेन ढक् प्रत्ययः भवति। तो एवं अत्र उक्तमस्ति कुर्वद्याभ्योऽणे कृते ढक्ष मण्डूकात् इति अणिच्च अर्थात् कुर्वादिभ्योऽणे कौरव्य इत्यत्र भवति ढक्ष मण्डूकात् इति सूत्रेण अत्र मण्डूक इति शब्दात् अण प्रत्ययः सति माण्डूक इति निष्पद्यते। अत्र यथाक्रमं टाम् गीपोः वादः कौरव्य इत्यत्र टाप् प्रत्ययस्य प्राप्तिः माण्डूक इत्यत्र अणं तत्त्वा टिड्ढाण इति सूत्रेण गीपः प्राप्तिः उभौ प्रत्ययौ अवादत्वेन प्रबाध्य अनेन स्फ प्रत्ययः षित्वात् अत्र षित्वात् अत्र ङीषीकृते सति कौरव्यायणी माण्डूकायनी इति एतौ द्वौ अपि प्रयोगौ सिद्ध्यतः। प्रश्नः भवति यदा कौरव्याणि इत्येव भवति भवान् उच्यते कथं कौरवीसेना अत्र कौरवीसेना इति स्वरूपं कथं स्यात् यतोहि अत्र कथं कौरवी इति भवति कौरवीसेना उच्यते अत्र तु कुर्वादिभ्योऽण्यो इति सूत्रेण ण्यो प्रत्ययः नास्ति कौरवी इत्यत्र अपितु तस्येदम् इति सूत्रेण कुरूणाम् इयम् इति विग्रहे तस्येदम् सूत्रे अण प्रत्ययः अणन्त्वादि ङीपि गुणे अवादेशे कृते कौरवी इति रूपं भवति। तस्येदम् इति विवक्षायाम् अणि कृते भविष्यति। कौरव्य माण्डूकयोरासुरेरुपसंख्यानम् इति वार्तिकं वर्तते अत्र स्मरति अयं काशिकाकारः। तो अत्र आसुरायणी शैशिकेषु अर्थेषु ञश्च इति अणि प्राप्ते
छ प्रत्ययः इष्यते। अत्र आसुर शब्दात् तत्र शैषिकेषु अर्थेषु अत्र यश्च इति सूत्रेण अत्र इणः प्राप्ति आसीत् तत्प्रवाद्य अत्र अनेन सूत्रेण अत्र छ प्रत्यय कृते सति आसुरीयः कल्पः इति भवति। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे वर्तते। पश्यामस्तावत् भाष्ये कीदृशं चिन्तनं वर्तते तस्मिन् सूत्रे। भाष्यकारः एकं वार्तिकम् अत्र स्तौति। कौरव्य माण्डूकयोरासुरे रूपसंख्यानम्। कौरव्य शब्दः, माण्डूक शब्दः, आसुरी शब्दः, एतेभ्यः अत्र स्फ प्रत्यये सति आसुराणि इत्यादि रूपाणि भवन्ति। तो अत्र किञ्चित् चिन्तनमस्ति। किं चिन्तनमस्ति? प्राचांशपद्धिता इति सूत्रपाठापेक्षया तत्थिति ग्रहणम् अत्र प्रत्याख्यातं वर्तते। आसुरी शब्दात् तु स्फस्य तद्धि संज्ञा प्रयोजनं तत्र वर्तते। अत्र इकारस्य लोपः। यतो हि भसंज्ञा भवति ये भसंज्ञा जातां ये तत्र यस्येति सूत्रेण अत्र इकारस्य लोपे कृते तानि तत्र रूपाणि सिद्ध्यन्ति इति मुख्यं प्रयोजनं वर्तते। अकारान्तात् तु स्फे सवर्ण दीर्घत्वे नापि रूपं सिद्ध्यति। किन्तु अकारान्तात् यदा स्फ प्रत्ययः भवति तदा अयं दोषः न भवति। सवर्ण दीर्घे दीर्घत्वेनापि तद्रूपस्य सिद्धिः भवितुम् अर्हति इति कथनस्य आशयः। अग्रे तत्र वार्तिकम् अत्र आयातं छश्चेति वक्तव्यम्। आसुरीयः कल्पः। अत्र आसुर शब्दात् अत्र छ प्रत्ययः अपि अनेन वार्तिकेन गृहीतः अस्ति। तेन आसुरीयः कल्पः एव रूपेण अत्रापि सिद्ध्यते। अग्रे तत्र सूत्रं वर्तते वयसि प्रथमे। वयसि प्रथमे इति सूत्रे कैयटः प्रतिपादयति काशिकाकारः प्रतिपादयति कालकृत शरीरावस्था यौवनादिः वयः। वै इति शब्देन कस्य ग्रहणं भवति? कालकृत शरीरावस्था। यथा कश्चन शिशुः भवति, अनन्तरं सः शिशुः अग्रे वर्धते, सः तत्र तस्य मुख्यावस्था भवति, बालः भवति, अनन्तरं सः तत्र किशोरः भवति, अनन्तरं युवा भवति, अनन्तरं तत्र अर्ध तस्य युवावस्था गता भवति, अनन्तरं वृद्धः भवति। प्रथमे वयसि यत् प्रातिपदिकं श्रुत्या वर्तते यथा वयस् इति, तथा स्त्रीत्व विवक्षायाम् अत्र ङीव प्रत्ययः भवति। यथा कुमार वयो विशिष्टा स्त्री, युव वयो विशिष्टा स्त्री। एवमेव अत्र विषये चिन्तनीयम्। अग्रे तत्र अत्र विचारः आयाति। तो तादृश प्रथमे वयसि विद्यमानं यत् प्रातिपदिकं स्त्रीत्व वर्तते तत्र स्त्रीत्वे दुरोत्ये स्त्रियां तत्र ङीव प्रत्ययः भवति। यथा कुमारत्व वयो विशिष्टा स्त्री कुमारी, किशोरत्व वयो विशिष्टा स्त्री किशोरी, वर्करत्व वयो विशिष्टा स्त्री वर्करी इति एवं तत्र शब्दाः अत्र समायाताः। एतेषां विषये संक्षेपेण अत्र किं करणीयं तदा उच्यते। अत्र प्रथम इति किम्? वयसि प्रथम इति शब्दः कथं वर्तते? प्रथमे वयसि वर्तमान इति तस्य तात्पर्यं वर्तते। अन्यथा स्थविर विषये वृद्ध विषये अपि अत्र टापि सति स्थविरा वृद्धा इति एव रूपेण वयस्य चरम इति वक्तव्यं। वयसि अचरमे इति वक्तव्यं। यथा बधूटे चिरटि इत्यपि द्वितीय वयोवचनादौ वचनौ अपि एतौ तत्र ग्राह्यम् एवं रूपेण अत्र समाहितम्। वयसि चरम। अग्रे तावत्
एतस्मिन् विषये उच्यते वयस्य चरम इति वक्तव्यं वधूटी चिरण्टी द्वितीय वचना हेतौ प्राप्त यौवना स्त्र्यभिधीयते वधूटी चिरण्टी इत्यपि उक्तं वर्तते एतेषाम् अपि यत्र ग्रहणं भवति द्वितीय वयो वचनौ एतौ वधूटी चिरण्टी इति द्वितीय वयो विशिष्टौ वर्तते अर्थात प्राप्त यौवना वधूटी चिरण्टी इति वक्तुं शक्यते एतस्य विषये अत्रोच्यते तत्र प्राप्त यौवना स्त्र्यभिधीयते इति अग्रे तत्र प्रश्नः भवति कन्या इति शब्दः कथं सिद्ध्यति कन्नी इति वक्तव्यम् अत्र ज्ञापिसति कथं कन्या इति उच्यते कन्यायाः कनेन च इति ज्ञापनात् कन्यायाः कनेन इति आदेशः भवति इति ज्ञापनात् अत्र उच्यते अत्र कन धातोः अत्र यः प्रत्ययः एव भवति तत्र अन्यस्य आवश्यकता न जायते एवं रूपेण वक्तुं शक्यते तो एवं उत्तानशया लोहितपादिका इति नैता वपः वयः श्रुतयः उत्तानशया लोहितपादिका इति एते शब्दाः ऊषः वाचिनः न सन्ति सामान्य रूपेण एतेषां गणना क्रियते तो एवं उत्तानशया लोहितपादिका नैताः वयः श्रुतयः अर्थात एते शब्दाः वयोवाचिनः न सन्ति प्रथम वयोवाची इति विषये तत्र न्यासकारः किञ्चित् कथयति आषोडशात् भवेत् बालो यावत् क्षीरान् न वर्तकः मध्यमः सप्ततिर् यावत् परतो वृद्ध उच्यते आषोडशात् भवेत् बालो अर्थात ऊन षोडश वर्षीयः तत्र बालः वर्तते यावत् क्षीरान्न वर्तकः यावत् क्षीरान्नं तत्र भुङ्क्ते मध्यमः सप्ततिर्यावत् 70 वर्षपर्यन्तं यावत् 70 वर्षीयः यावत् भवति तावत् तस्य मध्यमावस्था कथ्यते परतः वृद्ध उच्यते 70 सः वृद्धः भवति इति एतस्य तात्पर्यम् अत्र अवस्थात्रयस्य बाल्यत्व मध्यत्व वृद्धत्व तिस्रः अवस्थाः अत्र सूचिताः त्रीणि वयांसि अत्र सूचितानि सन्ति एवं वक्तुं शक्यते तानशालो इव नैताः वयः श्रुतः इत्येवं रूपेण अत्र कश्चन विचारः प्रकटितः काशिकाकारेण वयं तावत् एतद्विषये भाष्यग्रन्थं पश्यामः वयस्य चरमे इति वार्तिकम् वयस्य चरम इति वक्तव्यम् इहाप्यस्य स्यात् वधूटी चिरण्टी अर्थात चरमावस्था विरहिता या अवस्था सा अवस्था प्रथम वयोवाचित्वेन गृहीता स्यात् यतोहि त्रीणि वयांसि भवन्ति कौमार यौवन स्थविर तन्मतेन एतत् अचरमे इति वक्तव्ये सति कौमारावस्थायाः अपि ग्रहणं स्यात् यौवनावस्थायाः अपि ग्रहणं स्यात् वधूट चिरण शब्दयोः अत्र द्वितीया वयो कथनं भवति अतः वधूटी चिरण्टी इति शब्दौ तेन रूपेण गृहीतौ स्याताम् यतोहि अचरमावस्थे वधूटी चिरण्टी इति अवस्था नास्ति इति कृत्वा अनयोः ग्रहणे सति अत्र प्रत्ययः भवेत् एकसमान् न भवति उत्तानशया लोहितपादिका द्विवर्षा त्रिवर्षा अत्र कथं न भवति उच्यते नैतानि वयोवाचीनि एतानि प्रातिपदिकानि वयोवाचीनि न सन्ति कथं तर्हि वयो गम्यते सम्बन्धात् वयः गम्यते सम्बन्धात् इत्युक्ते विशेषण विशेष भाव लक्षणात्
यथा तेषां विशेषणं वर्तते तेन तत्र तेषाम् अवस्थायाः ज्ञानं भवितुमर्हति। यदि तर्हि यत्र सम्बन्धाद्वयो गम्यते तत्र न भवति इति इहापि न प्राप्नोति कुमारी इति। अत्र यदा सम्बन्धाद्वयो गम्यते तत्र तु न भवितुमर्हति यथा कुमारी इति। उच्यते अत्रापि सम्बन्धाद्वयो गम्यते। यत्र सम्बन्धाद्वयो गम्यते तत्र तु भवति, यत्र सम्बन्धाद्वयो न गम्यते यदि तर्हि सम्बन्धाद्वयो गम्यते तत्र न भवति इहापि न प्राप्नोति कुमारी इति। अत्र तु सम्बन्धाद्वयः न गम्यते। अत्रापि सम्बन्धाद्वयः कोऽसौ सम्बन्धः योऽसौ पुंसा सह असंप्रयोगः। पुंसा सह यः असंप्रयोगः अस्य प्रवृत्ति निमित्तम् न तु प्रथमं वयः तथा च वृद्धकुमारी इति प्रयोगः अपि भवति। पाणिगृहीति तु प्रथमवया अपि कुमारी शब्देन न उच्यते इति तस्य तात्पर्यम्। तो सम्बन्धादेव अत्र वयः गम्यते। यह पुनः सम्बन्धात् एतावत् उत्तानशय इत्यत्र सम्बन्धात् वयः गम्यते। यदा कर्तृत्वं विशेषितं भवति ततः उत्तरकालं वयः गम्यते। यदा कर्तृत्वं विशेषितं भवति ततः उत्तरकालं वयः गम्यते। यथा लोहितपादिका अत्र यदा बहुव्रीह्यर्थः विवक्षितः तत् उत्तरकालं वयः गम्यते। लोहिताः पादाः यस्याः सा लोहितपादिका एवं रूपेण उत्तरकालम् अत्र वयः गम्यते। द्विवर्षा त्रिवर्षा इति यस्य दिग्वर्थः विशेषतः उत्तरकालं वयः गम्यते। यदा दिग्वर्थः विशेषता भवति ततः उत्तरकालम् अत्र वयः गम्यते इति। तत्र उत्तरकालम् अनन्तरकालः तत्र वै इत्यनेन गम्यते। एतस्य विषये सम्बन्धादेव इति भाष्याशमादाय अत्र कैयटः किञ्चित् विशेषरूपेण व्याख्याति। तावत् कैयटग्रन्थं वयं पश्यामः। औत्पत्तिकाद् वाच्यवाचक भावलक्षणात् सम्बन्धादेव गम्यते सम्बन्धादेवात्र वयो गम्यते इत्यत्र औत्पत्तिकात् सम्बन्धात् वाच्यवाचक भावलक्षणात् सम्बन्धात् तत्र वयः ज्ञानं भवितुमर्हति। कुमार शब्दस्य प्रथम वयः प्रवृत्तिनिमित्तं साचार्य तु पुंसा सह असंप्रयोगम् उपादाय वृद्धायां यः तत्र कुमारी शब्दः प्रयोगः भवति तत्र गौडः भवति। सम्बन्धादिति कर्तृमात्रादेः अभिधेयस्य शब्द संबन्धस्य प्राणान्तरावगतेन विशेषणेन सम्बन्धात्। अत्र द्वितीयः यः सम्बन्धः अत्र वर्तते अत्र न पुनः संबंधात् पुनः संबंधात्। तो कर्तृमात्राधिविधेय शब्द संबंध से प्रमाणांतरावगतेन विशेषणेन संबंधात् इत्यर्थ इत्येवं तत्र कथं वर्तते। अर्थात् कर्तृमात्रादेः अभिधेयस्य जनस्य यह शब्द संबंधः तस्य शब्द संबंधस्य अन्येन प्रमाणेन ज्ञातत्वात् विशेषणेन संबंधः तस्य भवति। कर्तृत्वमिति यदा कर्तृत्वं विशेषं तदा उत्तरकालं वयः गम्यते। एतस्याः पंक्तेः अर्थः उत्तानशः इति। शेति क्रियायाः कर्तृ शब्दार्थः शेति क्रियायाः कर्तृ वर्तते शब्दार्थः भवति। यदा तु प्रकरणादिवशात् प्रथम वयो विशिष्टा कर्तृ प्रतीयते तदा प्रथम वयो विषयत्वं बहिरंगम इत्यर्थ इत्यस्य तात्पर्य। लोहित पादिका अत्रापि अन्य पदार्थ मात्रम शब्दार्थः लोहिताः पादाः यस्याः सा लोहित पादिका एवं रूपेण एतस्य विचारः। विप्र विशेष प्रतिपत्ति प्रकरणायत्ता विशेष प्रति विशेष ज्ञानम कदा भवति प्रकरणेन भवति। द्वे वर्षे भूता यस्या सा द्विवर्षा अत्र ठञ् प्रत्ययः भवति तस्य वर्षा लुक् इत्यनेन लोपः भवति एवं तत्र विचारः आयाति। इत्थम् अग्रे तावत् उच्यते यदि तर्हि यत्र सम्बन्धादेव वयः गम्यते
तत्र भवति इहाय प्राप्नोति कन्या इति। यत्र संबंधादेव वह गम्यते तर्हि अत्र कन्या इत्यपि प्राप्नोति। उच्यते निपातनात् एतसिद्धम्। कथं कि निपातनम्? कन्यायाः कनीन च अनेन तत्र निपातनं भवति। निपातनात् एतसिद्धम् भवति। इत्थं वयसि प्रथमेति सूत्र विषये विचारः। अग्रे सूत्रं वर्तते अपरिमाण विस्ताचित कम्बल्येभ्यो न तद्धित लुकि इति एतत् सूत्रं वर्तते। एतस्य सूत्रस्य अर्थं प्रतिपादयति काशिकाकारः। सः कथयति यत् अत्र अपरिमाणान्ताद्दिगोः विस्ताचित कम्बल्यांताच्च तद्धित लुकि सति ङीप् प्रत्ययः न भवति। अत्र द्विगोः इति सूत्रेण ङीपः अनुवृत्तिर्भवति इत्यस्मिन् सूत्रे। पूर्वेण ङीपः प्राप्तः प्रतिषिध्यते। तर्हि एतत् सूत्रम् अत्र निषेधसूत्रमस्ति। तो अपरिमाणवाचिनः दिगु समासेन समस्तः यः शब्दः एवं यह शब्दः विस्त शब्दः अचित शब्दः कम्बल्य शब्दः तदन्तात् अत्र यत्र तद्धित प्रत्ययस्य लुक वर्तते तत्र ङीप् प्रत्ययः न भवति। विस्तादीनामत्र यद् ग्रहणं वर्तते तत् परिमाणार्थं वर्तते। वितस्ति इति प्रमाणं भवति। विस्त इति वर्तते। सर्वतो मानम् अत्र परिमाणम्। अपरिमाणान्तात् तावत् पंचभिः अश्वैः क्रीताः पंचश्वाः दशाश्वाः इति अपरिणामवाचिनः। कालः संख्या च न परिमाणम्। कालवाची कालः यः भवति संख्या भवति तत् परिमाणत्वेन भवति। द्विवर्षा त्रिवर्षा द्वाभ्यां शताभ्यां क्रीता द्विशता त्रिशता रूपेण एते शब्दाः अत्र गृहीताः वर्तन्ते। एवं विस्तादिभ्यः द्विविस्ता त्रिविस्ता द्व्याचिता त्र्याचिता द्विकल्मल्या त्रिकम्बल्या इति एतानि उदाहरणानि अत्र दत्तानि। अपरिमाणेति किं? द्व्याढिकी त्र्याढिकी तद्धितलुकि किं? ससमाहारे पंचावीश्च दशाशीच एवं रूपेण अत्र विचारः समागतः। एतेषां समेषां तत्र विचारावसरे अत्र भाष्यकारः तस्मिन् सूत्रे वदति अपरिमाण विस्ताचित कम्बल्येभ्यो न तद्धित लुकि इति सूत्रे इमौ द्वौ प्रतिषेधौ अत्र उच्यते तत्र एकः शक्यः वक्तुम् अर्थात् अपरिमाण विस्ताचित कम्बल्येभ्यो इति तत्र स्वरूपद्वयं वर्तते। किन्तु इमौ द्वौ प्रतिषेधौ उच्यते तत्र एकः शक्यः वक्तुम् अत्र अनयोः एकः न वक्तव्यः। कथम्? एवं वक्ष्यामि अपरिमाणान्तात् तद्लुकि ङीप् भविष्यति। परिमाणान्तः यत् तद्धितः लुक् वर्तते एवं भूतः यत् प्रातिपदिकम् तस्मात् स्त्रीद्यते ङीप् प्रत्ययः भवति तस्य अर्थः जायते। तन्नियमार्थमत्र भविष्यति परिमाणान्तादेव तद्धित लुकि ङीप् भवति नान्यतः। परिमाणान्तः यः शब्दः तस्मादेव तद्धित लुकि सति अत्र ङीप् प्रत्ययः भविष्यति। केवलम् अत्र न भविष्यति अस्मात् सूत्रात्। अत्र परिमाणान्तः शब्दः एवं भूतः तत्र न भवति। ङीप् भवति परिमाणान्तादेव तद्धित लुकि ङीप् भवति अन्यत्र न भवति। ततः विस्ताचित कम्बल्येभ्यो न विस्त शब्दः अचित शब्दः कम्बल्य शब्दः एते सभी तद्धित लुकि न भवति। एवं रूपेण एतस्यापि व्याख्यानं सञ्जातं। यतो हि समयः सञ्जातः अतः अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारत।